सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। विश्वविद्यालयस्य कुलसचिवः कश्चन कदाचित् तस्य विश्वविद्यालयस्य भौतशास्त्रविभागाय एकं निमन्त्रणपत्रम् आगतं रशियादेशतः। अस्मद्विश्वविद्यालयं प्रति आगन्तव्यम् इति। प्रायः एतादृशानि निमन्त्रणपत्राणि सर्वाणि कुलसचिवनाम्ना एव आगच्छन्ति। तत्पत्रं प्राप्तवान् कुलसचिवः तां वार्तां न भौतविभागप्रमुखम् अवदत् न वा कुलपतिम्। व्यवस्थापनसमितिसभायां कदाचित् सः उद्घोषितवान्, रशियादेशस्य विश्वविद्यालयः कश्चन मां निमन्त्रितवान् इति। उन्नते पदे विद्यमानस्य वचने को वा सन्देहः प्राप्नुयात्? व्यवस्थापकसमित्या तस्य प्रवासाय धनव्यवस्था कृता। शुभप्रयाणाशंसनसमारम्भः अपि प्रवृत्तः। कुलसचिवः विमानम् आरुह्य देहलीम् अपि अगच्छत्। देहल्यां तेन विश्वविद्यालयधनसाहाय्यायोगस्य कार्यालयः अपि गतः। तत्र सः रशियादेशं प्रति स्वस्य गमनं साभिमानम् अवदत्। तत् श्रुतवतः तत्रत्यस्य अधिकारिणः मनसि सन्देहः उत्पन्नः। एतेन कथं निमन्त्रणं प्राप्तम्? निमन्त्रणं तु भौतशास्त्रविभागीयाय खलु आगतम् इति। विदेशेभ्यः आगतस्य निमन्त्रणपत्रस्य एका प्रतिकृतिः विश्वविद्यालयीयधनसाहाय्यायोगकार्यालयेन अपि प्राप्यते। सः अधिकारी तत्पत्रं परिशीलितवान्, तस्मात् वस्तुस्थितिः तेन अवगता। अतः सः कुलसचिवम् अवदत्, निमन्त्रणं भौतशास्त्रविभागप्रमुखाय खलु प्रेषितं? भवान् कथं गन्तुम् अर्हेत्? अन्यच्च भवान् प्राध्यापकपदं प्राप्तवान् अपि न इति। एतस्य श्रवणात् सः कुलसचिवः दिग्भ्रान्तः। स्वस्य योजना एवं विफलतां प्राप्नुयात् इति न ऊहितम् आसीत् तेन। यदि मम प्राध्यापकत्वं स्यात् इति कथमपि निर्वोढुं शक्यम् इति चिन्तयित्वा सः कुलसचिवः कुलपतिं दूरवाण्या प्रार्थितवान्, मम प्राध्यापकत्वं संस्तुत्य इदानीमेव भवता आदेशः प्रसारणीयः, अन्यथा मम मानः धूलिसात् भवेत् इति। तदा कुलपतिः अवदत्, अहं तादृशं संस्तुतिपत्रं कथं वा दद्याम्? भवता एतावता अपि प्राध्यापकत्वं न प्राप्तं। कः प्राध्यापकः, कश्च न इति विश्वविद्यालयधनसाहाय्यायोगः सम्यक् जानाति। अतः सर्वा अपि नियुक्तिः तस्य आयोगस्य अनुज्ञायाः प्राप्तेः अनन्तरम् एव भवति इति। अनन्यगतिकः सः कुलसचिवः देहल्याम् एव पक्षं यावत् वासं कृत्वा स्वनगरं प्रत्यागत्य सर्वान् अवदत्, मया रशियादेशं प्रति गत्वा आगतम् इति। एतावता वस्तुस्थितिः कैश्चित् ज्ञाता आसीत्। ते एतां विदेशयात्रावार्तां श्रुत्वा मनसि एव हसितवन्तः। सः एव कुलसचिवः अग्रे कुलपतिपदम् अपि भूषितवान्।